ॐ अच्चिन्ताय नमः ॐ अप्रमयाय नमः ॐ अद्विताय नमः ॐ अनिकेताय नमः ॐ अनुशासनप्रियाय नमः ॐ आत्मसाक्षिणे नमः ॐ अन्तर्यामिने नमः ॐ आनन्दाय नमः ॐ आत्मस्वरूपाय नमः ॐ आङ्ग्लभाषाविदुत्तमाय नमः ॐ ईश्वराय नमः ॐ उदारदयाय नमः ॐ उत्सहर्धकाय नमः ॐ एकस्मये नमः ॐ वे ॐकारविदे नमः ॐ करुणासागराय नमः कर्मपरायणाय नमः ॐ कालातीताय नमः ॐ कैवल्यस्वरूपाय नमः ॐ कृतात्मने नमः ॐ कृतकृत्याय नमः ॐ गीताज्ञानयज्ञप्रचारकाय